अम्मे नारायणा देवी नारायणा लक्ष्मी नारायणा भद्रे नारायणा। हाला हलाख्यान असुरान पुरातु निजक्नतुर विष्णु हरौ रणान्ते स्वेनैव वीर्येण जयो यमेवं तौ मोहितौ दर्पमवापतुश्च ततो विधिस्तौ तरुवद्विचेष्टौ तेजो विहीनावभिवीक्ष्य भीतः निमीलिताक्षः सकलं विचिन्त्य जानन् सुतान् दक्षमुखानुवाच पुत्रा हरिं पश्यत दुर्जटिं च यौनश्च शक्ति खलु शक्तिकोपात् ततो जगद्भारयुतोऽस्मि यूयं शक्तिं तपोभिः कुरुत प्रसन्नां शक्तिप्रसादेन हि पूर्ववत्तौ स्याताम् यशो वृद्धिरनेन वस्यात् शक्तिश्च यत्रावतरत्यमोघम् एतत्कुलं याति कृतार्थतां च शक्तिकटाक्षैर्जगतोऽस्तु भद्रम् एवं निशम्याशु हिमाद्रिमेत्य दक्षादयो ध्यानजपादिभिस्त्वाम् आराध्य भक्त्याब्दशतानि निन्युः दृष्टा पुरस्तैस्तु नुता त्वमाथ भीत्यालमार्त्या च हितं ददामि गौरी च लक्ष्मीश्च ममैव शक्ति तेषं भवे प्राग्हरये च दत्ते तौ शक्तिसाहाय्यत एव दैत्यान् निजघ्नतुः सत्यमिदं तु ताभ्यां हा विस्मृतं शक्त्यवमानदोषात् विनष्ट शक्ति खलु तावभूतां तौ पूर्ववत्स्तामिह शक्तिरेका जायेत दक्षस्य कुले मदीयां क्षीराब्धितोऽन्या च पुरारिराद्यां गृह्णातु पश्यादितरां च विष्णुः सर्वे स्वशक्तिं परिपूज्य माया बीजादिमन्त्रान् विधिवज्जपन्तः विराट् स्वरूपं मम रूपमेतत् सच्चित् स्वरूपं च सदा स्मरेत प्रयात तुष्टा जगतां शुभं स्यात् एवं त्वमाभाष्यतिरोदधात् कारुण्यतस्ते गिरिशो हरिश्च शक्तावभूतां निजकर्म कर्तुं मातः कटाक्षामयि ते पतन्तु मामास्तु मे शक्त्यवमानपापं सर्वान् स्वधर्मान् करवाण्यभीतो भद्रं मम स्यात् सततं नमस्ते। सर्वत्र देवी नाम संकीर्तनम् श्री महादेव्यै नमः।